सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ अत्र संस्कृत संभाषण कक्षायां सर्वासामपि भवतीनां सुस्वागतम्। योग वशिष्ठस्य श्लोक माध्यमेन वयं कानिचन वाक्यानि शिक्षामहे। तत्र अस्माभिः अष्टमश्लोकपर्यन्तं वाचनं कृतमस्ति पूर्वम्, अर्थज्ञानमपि ज्ञातं युष्माकं। तर्हि अग्रिमं नवमं श्लोकं पश्यामः इदानीं। पूर्वम् एकदा वाचनं भवेत्। अस्मिन्नर्थे पुरावृत्तम् इतिहासं वदामि ते। एकवारम् अहं वदामि, यतः नवीनाः अपि सन्ति तर्हि ते अपि ज्ञास्यन्ति। पूर्वमहं वदामि, पश्चात् भवत्यः। सम्यक्? अस्मिन्नर्थे पुरावृत्तम् इतिहासं वदामि ते। कारुण्याख्यः पुरा कश्चित् कारुण्याख्यः पुरा कश्चित् ब्राह्मणोऽधीतवेदकः ब्राह्मणोऽधीतवेदकः। एकवारं पुनरपि। अस्मिन्नर्थे पुरावृत्तम् इतिहासं वदामि ते। कारुण्याख्यः पुरा कश्चित् ब्राह्मणोऽधीतवेदकः। अग्निवेश्यस्य पुत्रोऽभूत् अग्निवेश्यस्य पुत्रोऽभूत् वेदाङ्गपारगः। सर्वाः अपि वदन्तु, वेदाङ्गपारगः। गुरोरधीतविद्यः सन् गुरोरधीतविद्यः सन् आजगाम गृहं प्रति आजगाम गृहं प्रति। तस्थावकर्म कृत्तूष्णीं तस्थावकर्म कृत्तूष्णीं संशयानुगृहे तदा संशयानुगृहे तदा। अग्निवेश्यो विलोक्याथ अग्निवेश्यो विलोक्याथ पुत्रं कर्म विवर्जितम् पुत्रं कर्म विवर्जितम्। प्राह एतद्वचो निन्द्यम् प्राह एतद्वचो निन्द्यम् गुरुः पुत्रं हिताय च गुरुः पुत्रं हिताय च। अस्तु, एतेषां त्रयाणां श्लोकानां वयम् इदानीम् अर्थं ज्ञास्यामः। पूर्वं मां पूर्वतनां कथां बोधयन्तु। साक्षी महोदय, भवती बोधयिष्यति? इदानीं यावत् का कथा प्रवृत्ता अस्ति, बोधयतु। कश्चित्
सुतीक्ष्ण नाम ब्राह्मणः अगस्त्यमुनेः पार्श्वे स्वस्य मनसः संशयं समाधातुं गतवान् अथवा कृतवान्। सः प्रश्नम् अपृच्छत् यत् ज्ञानकर्मणोः मध्ये मोक्षस्य साधनं किम्? केवलं मोक्षम् अथवा केवलं कर्म एव साधनम् अथवा केवलं ज्ञानमेव साधनम् अथवा उभयोः अपि साधनत्वं मोक्षविषये साधनं मोक्षविषये मुनिः तत्र पुनः अगस्त्यमुनिः समादधाति। किं करोति? समादधाति अर्थात् समाधानं करोति। कथं समाधानं करोति? दृष्टान्तेन अवगमयति। केन अवगमयति? दृष्टान्तेन निधि महोदय को अर्थः? उदाहरणेन ज्ञापयति। उदाहरणेन ज्ञापयति। किम् उदाहरणं वर्तते अन्तिम महोदयः तत्र? अन्तिम महोदये उदाहरणं किमस्ति? पक्षिणाम् उदाहरणं बोधयतु भवती। यथा आकाशे पक्षिणाम् उभाभ्यामेव पक्षाभ्याम् उड्डीयते तथा एव मोक्षस्य साधनमपि ज्ञानं कर्म च उभयमेव वर्तते। यथा आकाशे यथा खे यथा नभसि पक्षिणां गतिं पश्यामः, तत्र पक्षिणां गतिम् एकेन पक्षेण तु न भवति, उभाभ्यामेव पक्षाभ्यां भवति। यथैव पक्षिणां गमनम् आकाशे उभाभ्यामपि पक्षाभ्यामेव सम्भवति, तथैव अस्माभिरेवं विज्ञेयं यत् अस्माकं जीवने अपि जीवनमुक्तित्वं कथं भवितुम् अर्हति? उभाभ्यां ज्ञानकर्माभ्यां सम्यक् सन्निवेशेनैव भवितुम् अर्हति, न तु केवलेन ज्ञानेन, न तु केवलेन कर्मणा। इत्येवं समाधानं कृतम्। इत्येवम् उत्तरति अगस्त्यमुनिमहाभागः। कं प्रति उत्तरति? सुतीक्ष्णब्राह्मणं प्रति उत्तरति। उभाभ्यामेव पक्षाभ्यां यथा खे, अत्र पश्यन्तु, उभाभ्यामे वदन्तु अपि बहुशोभनं। यथा के पक्षिणां गतिः तथैव ज्ञानकर्माभ्यां जायते परमं पदम्। एतत् जीवनस्य अतीव बहुमूल्या शिक्षा वर्तते अस्माकं कृते, सदैव स्मरणीयमपि। एषः बहुशोभनः श्लोकः वर्तते। एताः नवीनाः अपि बालिकाः सर्वाः अपि मया सार्धम् एकवारं वदन्तु। उभाभ्यामेव पक्षाभ्याम् उभाभ्यामेव पक्षाभ्याम् यथा खे पक्षिणां गतिः तथैव ज्ञानकर्मभ्याम् जायते परमं पदम्। केवलात् कर्मणो ज्ञानान् न हि मोक्षोऽभिजायते। किन्तु भाभ्यां भवेन्मोक्षः
किन्तु भाभ्यां भवेन्मोक्षः किन्तु भाभ्यां भवेन्मोक्षः साधनं तु भयं विदुः साधनं तु भयं विदुः साधनं तु भयं विदुः साधनं तु भयं विदुः सम्यक् बहु शोभनं बोधितवती अस्ति साक्षी महोदया अस्याः कृते करतालं भवेत् उपविशतु पुनः एतावत् अस्माभिः दृष्टं यद् एषः सुतीक्ष्णो नाम कश्चित् ज्ञानवान् अपि ब्राह्मणः संशयमापन्नः यतोहि एते विषयाः अतीन्द्रियविषयाः वर्तन्ते यदि कश्चित् वदति फलस्य खादनेन बुभुक्षा शान्तिर्भवति तर्हि एतत्तु सम्यक् वर्तते अस्माकं कृते एषः ऐन्द्रिकः विषयः वर्तते वयं फलं खादितुम् अर्हामः तत्र च ज्ञातुम् अर्हामः द्रष्टुम् अर्हामः अनेन फलभक्षणेन शुद्धाक्षान्तिर्भवति न वा भवति सम्यक् एतत्तु ज्ञातुं शक्यते परं यदा यदा वार्ता भवति मोक्षविषये मुक्तिविषये तर्हि तु एषः विषयः इन्द्रियैः ज्ञातुं न शक्यते तर्हि अतीन्द्रियेषु विषयेषु संशयः भवितुम् अर्हति पुनः सुतीक्ष्णः यद्यपि ज्ञानवान् वर्तते यद्यपि शास्त्रवान् वर्तते पुनरपि तस्य मनसि अस्मिन् विषये अस्मिन् सूक्ष्मे विषये सन्देहः आगतः तर्हि सन्देहे सति किं कर्तव्यं सन्देहे सति पुनः अनुसन्धानं कर्तव्यं पारिभाषिके प्रथमैव परिभाषा श्रुता अस्ति व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इदानीं किं भवति केषाञ्चित् मनुष्याणां कस्मैश्चित् विषये सन्देहो भवति ईश्वरः अस्ति न वा अस्ति पुनः ते किं कुर्वन्ति पुनः तस्मिन् विषये ते निरासक्तमनसाः भवन्ति तस्मिन् विषये पुनः रुचिमेव न गृह्णन्ति तेषां पुनः एतादृशी मनोवृत्तिर्भवति केचन जनाः एवमेव ईश्वर इति मायारूपं रचयन्ति वस्तुतः ईश्वरः कश्चिदपि नास्त्येव मोक्ष इत्येवम् आलपन्ति केचन जनाः परं वस्तुतः मोक्षनाम्ना किमपि नास्त्येव एवं केचन जनाः असद्वृत्तिं धारयन्ति किं धारयन्ति असद्वृत्तिं धारयन्ति पुनः तत्र महात्मना कात्यायनेन महात्मना पतञ्जलिना च अस्माकं प्रबोधः क्रियते किं क्रियते प्रतिभा महोदये अस्माकं प्रबोधः क्रियते यत् केवलं सन्देहमात्रादेव एवं न चिन्तनीयं यत् किमपि अप्रामाणिकं वर्तते सन्देहो भवति कस्मिंश्चित् विषये पुनः तद्वस्तु जातमेव असत्यं वर्तते अथवा अप्रामाणिकं वर्तते एतद् न हि चिन्तनीयं पुनः किं करणीयं व्याख्यानतो विशेषप्रतिपत्तिः व्याख्यानतः विशेषस्य ज्ञानं कर्तव्यं सन्देहः कथं भवति यदा सामान्यधर्माणां तु ज्ञानं भवति परं विशेषधर्माणां ज्ञानं न भवति तदा सन्देहो भवति यथा पश्यतु दूरतः काचित् बालिका आगच्छति मम सन्देहो भवति एषा साक्षी वा वर्तते एषा अन्या वा वर्तते कथं सन्देहो भवति यतः दूरतः सामान्यधर्माणां सामान्य ये गुणाः सन्ति विद्यालयस्य वेशभूषां धारयन्ति युष्माकम् उन्नतता अपि समा एव प्रतीयते दूरतः मुखस्य वैशिष्ट्यं यदस्ति तद् न गृह्यते तर्हि सन्देहो भवति पार्श्वे आगच्छति चेत् अन्येषामपि कलानाम् अन्येषामपि शरीरसंरचनानां सम्यक् ज्ञानं भवति तर्हि विशेषस्य ज्ञाने सति सन्देहस्य निराकरणं भवति इति कृत्वा उच्यते व्याख्यानतो विशेषप्रतिपत्तिः यत्र सन्देहः तस्य अप्रामाणिकता इति न विचारणीयं तत्र किं कर्तव्यं तत्र विशेषस्य ज्ञाने पुरुषार्थः करणीयः तत्र किं कर्तव्यं
विशेषस्य ज्ञानस्य विषये पुरुषार्थः करणीयः। विशेषस्य ज्ञानेन पुनः अस्माकं सन्देहः निवृत्तिर्भवति। विशेषस्य ज्ञानं कथं भविष्यति? ये अस्माकं इन्द्रियगोचराः विषयाः वर्तन्ते तेषां तु विशेषस्य ज्ञानम् इन्द्रियैः कर्तुं शक्यते, परं ये हि अतीन्द्रियाः विषयाः सन्ति, ये हि अतीन्द्रियाः विषयाः सन्ति, तत्र विशेषस्य ज्ञानं कथं भवितुम् अर्हति? तर्हि तत्र तु विशेषज्ञानां सन्निधानेनैव तेषां सामीप्येनैव विशेषस्य ज्ञानं भवितुम् अर्हति। ये केचन महात्मानः तस्मिन् विषये तत्तद् विषये ये विशेषज्ञाः सन्ति, यथा युष्माकं गणितविषये कश्चित् सन्देहो भवति, भवत्यः परस्परमपि चर्चां कुर्वन्ति, पुनरपि समाधानं कर्तुं न शक्नुवन्ति, पुनः किं कुर्वन्ति भवत्यः? आचार्यं पृच्छन्ति, एवमेव तु भवति। आचार्यमपि कम् आचार्यं पृच्छन्ति? यः आङ्ग्लभाषां जानाति तं पृच्छन्ति वा, अथवा यः सामाजिकविज्ञानं जानाति तं पृच्छन्ति? कं पृच्छन्ति? यः गणितस्य एव विशेषज्ञो भवति, यः गणितं जानाति तमेव पृच्छन्ति भवत्यः। तथैव अतीन्द्रियेषु विषयेषु येषां कुशलता वर्तते ते पुनः तत्र प्रष्टव्याः। अर्थात् सामान्यरूपेण यस्मिन् विषये सन्देहः तस्य विषयस्य ये केचन विशेषज्ञाः तेषाम् अस्माभिः सन्निधिः कर्तव्या भवति। पुनः तेषां सन्निध्या वयं तस्मिन् विषये सन्देहस्य अपाकरणं कर्तुम् अर्हामः। वैदेही महोदये, किं कर्तुम् अर्हामः? सन्देहस्य अपाकरणं कर्तुम् अर्हामः। ध्यानमत्रैव भवेत्। सम्यक्। पुनः इति कृत्वैव सुतीक्ष्णो नाम ब्राह्मणः कश्चिद् यदा संशयाकृष्टमानसः सञ्जातः पुनः स जानाति यद् मुनिः अगस्तिः अस्मिन् विषये अति विशेषज्ञः वर्तते, तस्य प्रख्यातिः अस्मिन् विषये सुदूरं यावत् गता वर्तते। जनाः तस्मिन् विषये अगस्त्यमुनिमेव प्रमाणभूतं स्वीकुर्वन्ति इति कृत्वा सुतीक्ष्णः मुनिः कुत्र गतः? अगस्त्यमुनिं निकषागतः। क्व गतः? अगस्त्यमुनिं निकषागतः। पुनः अगस्त्यमुनिमहोदयः महाभागः एकेनैव श्लोकेन तस्य समाधानं कृतवान्। केन श्लोकेन? उभाभ्यामेव पक्षाभ्यां यथा खे पक्षिणां गतिः तथैव ज्ञानकर्माभ्यां जायते परमं पदम्। अपि च द्वितीयेन श्लोकेन किं न अवगन्तव्यं तदपि बोधितवान्। किं न अवगन्तव्यं? केवलात् ज्ञानान् मुक्तिः भवति, एतद् न अवगन्तव्यम्, एतद् न स्वीकर्तव्यं। केवलात् कर्मणः मुक्तिः, एतदपि न स्वीकर्तव्यम्। किन्तु पुनः किं स्वीकर्तव्यम्? उभाभ्याम् एव मोक्षः इत्येव स्वीकर्तव्यम्। सम्यक्। अस्मिन् अर्थे पुरावृत्तम्। अस्मिन् अर्थे अर्थात् अस्तु, पूर्वं विभक्तिवचनं बोधयन्तु। अस्मिन् अर्थे, अस्मिन् इति सप्तम्याः एकवचनम्, अर्थे इति सप्तम्याः एकवचनं। पुरावृत्तम्, इतिहासं, पुरावृत्तं प्रथमान्तमपि भवितुमर्हति, द्वितीयान्तमपि। अत्र द्वितीयान्तं वर्तते। पुरावृत्तम् इतिहासं वदामि। पहले घटित इतिहास को मैं तुम्हें बताता हूँ, इतिहास को बताता हूँ। इतिहास की द्वितीयान्तम् इतिहासं, तस्यैव विशेषणं वर्तते पुरावृत्तं, तदपि द्वितीयान्तं भविष्यति पुनः। सम्यक्। पुरावृत्तं द्वितीयान्तम् इतिहासं द्वितीयान्तं पदं वदामि इति क्रियापदं ते इति नैव, सह तौ ते वाला नहीं है। ते तेम अर्थात तुम्हारे लिए युष्मद् शब्दस्य रूपं वर्तते। त्वा वाम वह, ते वाम वह, ये रूप होते हैं ना।
तो ते वाम वह वाला ते है ये तुम्हारे लिए, ठीक है। चतुर्थ्याः एकवचनान्तं रूपम अथवा षष्ठ्याः अपि स्वीकर्तुं शक्यते। ते कृते, फिर वहां अध्याहार करना पड़ेगा, ते कृते तुम्हारे लिए, ठीक है। अस्मिन् अर्थे पुरावृत्तम, देखो हम पश्यन्तु अत्र, जब हम कोई बात समझाते हैं तो पहले घटी हुई किसी घटना का उदाहरण देके समझा सकते हैं। तो पहले दृष्टांत से समझा दिया है। अगस्ती मुनि जी ने सुतीक्ष्ण जी को पहले उदाहरण से समझाया है, और अब कैसे समझा रहे हैं? अब इतिहास की एक घटना से। अस्मिन् अर्थे, अस्मिन्नेव विषये पुरावृत्तम, पुरावृत्तम अर्थात पुरा घटितम, पुरा काले घटितम एकम इतिहासम ते वदामि, एक कहानी तुम्हें सुनाता हूँ। क्या सुनाता हूँ? अब कहानी हम कल सुनेंगे, ठीक है। पुरावृत्तम इतिहासम वदामि ते। अस्तु अद्य तावदेव। ओम शांति शांति शांति। ओम श्री परमात्मने नमः। ओम श्री गुरुभ्यो नमः। ओम सर्वेभ्यो नमः। ओम।